वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यो नमः। शुद्धिकौमुदी वर्गे सप्तचत्वारिंशत्तमं सत्रम् एतदस्ति। पूर्वतने सत्रे वयं पुस्तके 5सप्तत्यधिकशततमं पृष्ठं परिशीलितवन्तः आस्म। अद्य ततः अग्रिमं पृष्ठं 6सप्तत्यधिकशततमं पृष्ठं ततः परिशीलनं कुर्वन्तः गच्छामः। प्रथमं वाक्यम् अस्ति, बालः जलं निपाय निर्गतवान्। बालः गृहम् आगतवान्, पिपासा इति उक्तवान्, माता जलं दत्तवती। बालः जलं पीतवान्, अनन्तरं निर्गतवान्। तदा तस्मिन् प्रसंगे एतद् वाक्यम् उक्तमस्ति, बालः जलं निपाय निर्गतवान्। नि इति उपसर्गोऽपि अत्र योजितः अस्ति। जलं निपाय निर्गतवान्। निपाय इति वक्तुं शक्यते वा इति प्रश्नः। निपाय इति साधु एव रूपम्। निपीय इत्यपि भवितुम् अर्हति। किमर्थम् इति चेत् अनयोर्मध्ये निपीय इति रूपस्य प्रसिद्धिः अधिका। तत्र तत्र निपीय इति रूपस्य प्रयोगः श्रुतः भवति। एवं सति निपाय इति यदा उच्यते साधु वा असाधु वा इति प्रश्नः भवितुम् अर्हति। ग्रन्थकारः वदति निपाय इति शुद्धमेव रूपं, निपीय इत्यपि भवितुम् अर्हति। कथम् इति चेत् वयं लोके आधिक्येन पिबतेः एव प्रयोगं कुर्मः पानार्थे। जलं पिबति, पाने धातुः, जलं पिबति इत्यादि तस्मिन् अर्थे पिबतेः एव अधिकम् उपयोगं कुर्मः। तस्य धातुः पाने इति धातुः, पा धातुः। निपूर्वकस्य पा धातोः लेपि निपाय इति रूपं। वस्तुतः पिबति इति वदामः, पापाने धातुः। पीत्वा इति वदामः, तत्रापि पापाने धातुः। लेपि निपाय इत्येव वक्तव्यं वस्तुतः। निपूर्वकस्य धातोः पा धातोः लेपि निपाय इति रूपं। तर्हि पीत्वा, त्वा प्रत्यये सति पीत्वा इति कथम् आगतम् इति प्रश्नः भवति चेत्, पीत्वा इत्यत्र घुमास्था गापाजहासि हातिसां हलि इति सूत्रेण ईत्वं विहितम्। विशेषतया तत्र यद्यपि धातुः पा धातुः एव, एतेन सूत्रेण तत्र ईकारः विहितः अस्ति, तदा पीत्वा इति रूपं भवति। ल्यप् यदा भवति, ल्यपितु न ल्यपि इति सूत्रेण ईत्वस्य निषेधः विहितः अस्ति। त्वा अस्ति चेत् ईत्वं भवति, त्वा इत्यस्य स्थाने लेप् भवति चेत् ईत्वस्य निषेधः भवति, अतः पा इत्येव तिष्ठति। लेपितु न ल्यपि इति सूत्रेण ईत्वस्य निषेधः विहितः, अतः निपाय इत्येव रूपम्। एतस्य तात्पर्यं निपीय इति रूपम् असाधु इति न, निपीय इति रूपमपि अस्ति। कथम् इति चेत् पीङ् पाने इत्यपि कश्चन धातुः अस्ति। धातुद्वयं, पा पाने इति एकः धातुः, पीङ् पाने इति अन्यः धातुः।
तस्य नाम पीङ् पाने इति धातोः ल्यबन्तं रूपं निपीय इति। पिबादेशार्हस्य पाधातोः ल्यबन्तं रूपं यदि इष्येत तर्हि निपाय इत्येव प्रयोक्तव्यम्। अतः वयम् अस्माकं संस्कारवशात् अथवा पूर्वं यत् पठितमस्ति तस्मात् कारणात् निपीय इति कदाचित् वदेम चेत् तदपि साधु एव इति साधयितुं शक्यते, किन्तु तत्र धातुः भिन्नः। अहं यथा उक्तवान् बहुत्र निपीय इति रूपस्यैव प्रयोगः अधिकः। कुवलयानन्दग्रन्थः अस्ति, तत्र एकः श्लोकः अस्ति, हालाहलो नैव विषं विषं रमा जनाः परं तत्र व्यत्ययं मन्वते निपीय जागर्ति सुखेन तं शिवः स्पृशन्निमा मुह्यति निद्रया हरिः। तस्मिन् श्लोके निपीय इति प्रयोगः कृतः अस्ति। पीत्वा इत्येव अर्थः। इत्युक्ते तत्र पीङ् पाने इति धातुः तस्य लिपि निपीय इति रूपं भवति। पा धातुः चेत् निपाय इत्येव वक्तव्यम् इति निर्णयः। अग्रिमं वाक्यमस्ति, अध्यापकः बालकं बहुधा प्रशंसितवान्। प्रशंसितवान् इति अपशब्दः। शंसति इति लट्लकारे रूपं तु शंसति इत्येव, संशयः नास्ति, किन्तु प्रशंसितवान् इति न भवति। प्रशंसितवान् इति अपशब्दः, प्रशस्तवान् इति प्रयोक्तव्यम्। यदि अनुस्वारघटितरूपस्य एव प्रयोगे प्रबलेच्छा प्रशंसितवान् तस्यैव प्रयोगः करणीयः इति इच्छा अस्ति चेत् तर्हि प्रशंसां कृतवान् इति प्रयोक्तव्यम्। प्रशंसितवान् इति न वक्तव्यं, प्रशंसां कृतवान् इति प्रयोक्तव्यम्। स्तुत्यर्थकात् शंसु धातोः क्तवतु प्रत्यये यस्य विभाषा इति सूत्रेण इटः निषेधः विहितः अस्ति। उदितो वा इति सूत्रेण क्त्वायाम् इटः विकल्पात् यस्य विभाषा इति सूत्रेण इटः निषेधः। अतः प्रशस्तवान् इत्येव रूपं भवति, इटः निषेधः। प्रशस्तवान् इड्रहितं रूपमेव वक्तव्यं भवति। शंसु इत्यत्र शकारोत्तरं यः अनुस्वारः श्रूयते तस्य लोपः अनिदितां हल उपधायाः किति इति सूत्रेण। अतः क्तवतु प्रत्यये परे, क्तवतु आरम्भे ककारः अस्ति, क्तवतु प्रत्यये परे न अनुस्वारस्य श्रवणं। क्तः प्रत्ययेपि क्तवतु प्रत्ययेपि अनुस्वारस्य श्रवणं न भवति, किन्तु प्रशंसा प्रशंसति इत्यादिषु अनुस्वारस्य श्रवणमस्ति। अतः अनुस्वारस्य श्रवणात् केषाञ्चित् भ्रान्तिः। प्रशंसा इति शब्दः अस्ति, प्रशंसति इति क्रियापदं बहुवारं श्रुतमस्ति, तस्मात् कारणात् भ्रमः भवति इत्यस्ति चेत् केषाञ्चित् भ्रान्तिः प्रशंसितवान् इति रूपं साधु स्यात् इति भ्रान्तिः भवति। एतस्यैव धातोः कर्मणि रूपमपि प्रशस्यते इति रूपं, न तु प्रशंस्यते। प्रशंसति इति कर्तरिप्रयोगः, प्रशंसति कर्मणि प्रयोगः तद्वदेव। प्रशंस्यते इति केचन वदन्ति, न, कर्मणि प्रयोगे प्रशस्यते इति वक्तव्यम्। प्रशस्यते इत्यत्र यक् प्रत्ययः, कर्मणि यक् प्रत्ययः, सः कित् अस्ति, यक् तत्र ककारस्य इत् भवति, तस्मात् अनुस्वारस्य लोपः। प्रत्यये ककारः अस्ति वा नास्ति वा द्रष्टव्यं। क्तः प्रत्ययः, क्तवतु प्रत्ययः, यक् प्रत्ययः, सर्वत्र ककारः अस्ति, तस्य ककारस्य इत् भवति, तस्मात् कारणात्
अनुस्वारलोपः। यदि बहुधा प्रयोगः श्रूयेत, प्रशंसितवान् प्रशंसितवान् इत्येव बहुधा प्रयोगः श्रूयते इति भवन्तः यदि वदन्ति, यदि बहुधा प्रयोगः श्रूयेत तर्हि स्वार्थण्यन्तात् क्तवतु प्रत्यये कृते रूपमिदं कथञ्चित् साधनीयम्। अनिवार्यं चेत् एतदपि साधयितुं शक्यते, किन्तु अनिवार्यतया कथञ्चित् साधनीयं भवति। तदपेक्षया अनुस्वाररहितस्य रूपस्य प्रयोगः एव वरम् इति ग्रन्थकारस्य आशयः। अग्रिमं वाक्यमस्ति, अस्माभिः नूतना योजना आरभणीया अस्ति। नूतना योजना आरभणीया अस्ति। आरभणीया इति अपशब्दः, आरम्भणीया इति प्रयोक्तव्यम्। आरम्भणीया इति प्रयोक्तव्यम्। राभस्यार्थकात् रभधातोः रभराभस्ये इति धातुः। राभस्यार्थकात् रभधातोः अनियर् प्रत्यये कृते सति रभेरश्लिटोः इति सूत्रेण नुमागमः भवति। अनियरः अजादित्वात्, अनियर् इति धातुः अजादिः धातुः अस्ति, तस्मात् कारणात् तत्र नुमागमः भवति। अतः आरम्भणीया इति साधुरूपम्। तव्यति तु आरब्धव्यम् इति नुमागमरहितं रूपं तव्यतः अजादित्व अभावात्। अनियर् अकारः आरम्भे अस्ति, अजादिः धातुः, किन्तु तव्यत् आरम्भे तकारः अस्ति, अजादिः नास्ति, तस्मात् कारणात् तत्र नुम् नास्ति। अतः तत्र तु आरब्धव्यम् इत्येव। आरब्धव्यम् आरम्भणीयम् इति भेदः अस्ति, ज्ञातव्यम्। अग्रिमं वाक्यमस्ति, बालकः ससन्तोषं फलं भुनक्ति। बालकः सन्तोषेण ससन्तोषं फलं भुनक्ति। भुनक्ति इति न प्रयोक्तव्यम्, भुङ्क्ते इति प्रयोक्तव्यम्। किमर्थम् इति चेत् भुजधातुः पालने अभ्यवहारे च अस्ति। अर्थद्वयं, पालनं देशादीनां रक्षणं पालनम् इति एकः अर्थः। द्वितीयः अर्थः अस्ति अभ्यवहारः, भक्षणं खादनम् इत्यादिकं सोऽपि अर्थः अस्ति। स च धातुः उभयपदी अपि। भुनक्ति अस्ति, भुङ्क्ते इत्यस्ति उभयपदी, किन्तु भुजो अनवने इति सूत्रेण तस्मात् धातोः पालनभिन्नार्थे, अनवने, अवनं नाम पालनं, पालनम् इत्यर्थे न, पालनभिन्ने अर्थे आत्मनेपदं विहितम्। पालनं रक्षणम् इत्यस्मात् भिन्नः अर्थः अस्ति चेत् तत्र आत्मनेपदित्वं नित्यं भवति। इदानीं बालकः फलं भुङ्क्ते इत्युक्ते फलं सः किं करोति, न रक्षति, सः खादति। तस्मात् कारणात् पालनभिन्नः अर्थः अस्ति, तस्मात् कारणात् फलं भुङ्क्ते इति वक्तव्यं। भुङ्क्ते इत्येव साधु। तर्हि भुनक्ति इत्यर्थोऽपि भवति। यदि फलं पुरतः स्थापयित्वा बालः फलं रक्षति, अवनं करोति, इत्युक्ते अन्यः चोरः आगत्य फलं यथा न नयेत् तथा सः रक्षति इति अर्थं वयं वदामः इति भवन्तः यदि वदन्ति, तस्मिन् अर्थे भवति। बालः फलं भुनक्ति इत्यपि भवितुम् अर्हति। प्रायशः भुनक्ति इत्युक्ते भोजनम् इत्यर्थे एव प्रयोगः क्रियते। तस्मिन् अर्थे तु भुनक्ति इति न वक्तव्यं, भुङ्क्ते इत्येव वक्तव्यम्। अग्रिमं वाक्यमस्ति, अद्यत्वे
सर्वेपि पुस्तकानि मुद्रापयन्ति। पुस्तकमुद्रणम् इति तु इदानीम् अत्यन्तं सुकरं कार्यमस्ति, बहु कष्टं नास्त्येव। सङ्गणके अक्षरसंयोजनं कृत्वा अनन्तरं दद्मः चेत् मुद्रणं कुर्वन्ति अन्ये। अतः इदानीं सर्वेपि पुस्तकानि मुद्रापयन्ति। मुद्रापयन्ति इति न वक्तव्यम्, मुद्रयन्ति इति प्रयोक्तव्यम्। सर्वेपि जनाः पुस्तकानि मुद्रयन्ति इति वक्तव्यम्। किं मुद्रयति इत्युक्ते मुद्रां करोति इति मुद्रयति, मुद्रां करोति इति मुद्रयति। तत्करोति तदाचष्टे इति वार्तिकेन निच् तत्र निचि परे आत्वस्य अभावात् अर्तिह्री इति सूत्रेण न पुक् मुद्रापयति इति यत् प्रयुक्तमस्ति पकारसहितं रूपं, पकारः कथमागतः चेत् पुक् आगतमस्ति इति वदन्ति, किन्तु सूत्रेण पुक् नास्ति। अतः मुद्रापयति इति रूपम् असाधु एव। अतः किं वक्तव्यं? जनाः पुस्तकानि मुद्रयन्ति इति वक्तव्यम्। एतद्विषये किञ्चित् चिन्तनीयम् अस्ति। किं चिन्तनीयमस्ति इति चेत् कौमुद्यां वण्टापयति लज्जापयति इति रूपनिर्देशावसरे लिख्यते ग्रन्थकारेण अदन्तेषु पाठबलात् अदन्तत्वे वृद्धिः इति अन्ये शाकटायनस्तु कथादीनां सर्वेषां पुकम् आह इति। अदन्तपाठः प्रयोजनहीनः न भवेत् इत्यतः अतो लोपं बाधित्वा अचोङिणिति इति वृद्धौ अर्तिर्ह्री इति पुक्। एषः पुक् कथादीनामेव, यद्यपि पुक् विहितमस्ति तद् कथादीनां केषाञ्चिदेव, तत्रापि शाकटायनमते एव, अन्येषां सर्वेषां मते नास्ति। शाकटायनः इति कश्चन वैयाकरणः, तस्य मते एव एतमेव अंशम् आदाय केचन मुद्रापयति इत्यादीनि रूपाणि प्रयुञ्जीरन् एतादृशरूपाणामपि प्रयोगं कुर्युः। तस्य साधुता तु चिन्त्या एव भवति। एकम् अवगन्तव्यम्, एतादृशेषु सर्वेषु शास्त्रग्रन्थेषु एषः प्रयोगः चिन्त्यः इति ग्रन्थकारः चिन्त्यः इति लिखति चेत् तस्य तु तत्र अनुमतिः नास्ति इत्येव धारणा। एषः प्रयोगः चिन्त्यः, अस्य साधुता तु चिन्त्या एव भवति। इत्युक्ते अस्य ग्रन्थकारस्य तु तत्र सहमतिः नास्ति इत्येव अवगन्तव्यम्। मुद्रापयति इति प्रयोगप्राचुर्यं दृश्यते। इदानीं पुरातनपुस्तकेषु निर्णयसागरमुद्रणालये मुद्रापितम् इति किमपि कुत्रचित् दृश्यते। अतः मुद्रापयति इति प्रयोगप्राचुर्यं दृश्यते इति यदि भवन्तः मन्यन्ते तर्हि संज्ञापूर्वकविधेः अनित्यत्वात् लोपः न भवति, आकारस्य इति कथञ्चित् समाधेयं भवति। बहुत्र प्रयोगाः दृश्यन्ते इति भवन्तः वदन्ति चेत् कथञ्चित् समाधानं वक्तव्यम् इति ग्रन्थकारः वदति। अग्रिमं वाक्यं, भोः बाला सम्यक् अभ्यस्तव्यं भवता। भवता सम्यक् अभ्यस्तव्यम्। अभ्यस्तव्यम् इति अपशब्दः, अभ्यसितव्यम् इति प्रयोक्तव्यम्। अभ्यसितव्यम् इकारसहितं रूपम्। अभिपूर्वकः क्षेपणार्थक असु धातुः, असुक्षेपणे इति धातुः सेट् अस्ति। तव्यति इतः प्राप्त्या
अभ्यस्तव्यम् इत्यत्र तव्यत् प्रत्ययः, अभीति उपसर्गः, अनन्तरम् असु धातुः, इट् प्रत्ययः, तदा इटः प्राप्त्या तव्यत् प्रत्ययः इट् अस्ति, इटः प्राप्त्या अभि असितव्यम् इति रूपं सन्धिः भवति, अभ्यस्तव्यम् इति रूपं भवति। अभ्यसितव्यम्, अभ्यसितव्यम् इति रूपं भवति। निष्ठायां तु इट् न, निष्ठा नाम क्त प्रत्ययः, क्तवत् प्रत्ययः अस्ति चेत् तत्र इट् न भवति। यस्य विभाषा इति सूत्रेण, यथा इदानीं रघुवंशे प्रसिद्धं पद्यमस्ति, शैशवेभ्यस्तविद्यानाम् अभ्यस्तविद्यानाम्, अभ्यस्त इति कथम् अभवत्? तत्रापि एष एव धातुः, असु धातुरेव, अभि इति उपसर्गः, कथम् अभ्यस्तम् इत्यभवत् इति चेत् तत्र क्त प्रत्ययः। अतः निष्ठा प्रत्ययः अस्ति चेत् इट् न भवति। अत्र तव्यत् प्रत्ययः अस्ति, सः प्रत्ययः निष्ठा प्रत्ययः नास्ति। निष्ठायां तु इट् न, यस्य विभाषा इति सूत्रेण। क्त्वायाम् उदितो वा इति इटः वैकल्पिकत्वात् यस्य विभाषा इत्यस्य प्रवृत्तिः भवति। अभ्यस्तवान् इत्यादिषु स्थितम् इडभावं मनसि निधाय, यथा अभ्यस्तम् अभ्यस्तवान् इत्यादिषु विद्यमानम् इडभावं मनसि निधाय भ्रमवशात् तव्यति अपि इडभावयुक्तं रूपं प्रयुञ्जते, तद् असत्। अतः तव्यत् प्रत्यये सति अभ्यसितव्यम् इत्येव वक्तव्यम्। तुमुनि तु, तुमुनि अपि अभ्यसितुम् इति इट् सहितमेव रूपं प्रयोक्तव्यं स्यात्। तुमुनि अभ्यसितुम् इत्येव, क्ता चेत् अभ्यस्तम् इत्येव। अग्रिमं वाक्यमस्ति, तद्दृष्ट्वानन्तरं तेन निर्गतम्, तद्दृष्ट्वानन्तरं तेन निर्गतम्, तस्य दर्शनस्य अनन्तरम् इति प्रयोक्तव्यम्। अनन्तर शब्दः वा परिहरणीयः, मार्गद्वयमेकं, तस्य दर्शनस्य अनन्तरं तेन निर्गतम् इति वक्तुं शक्यते, अथवा अनन्तर शब्दः परिहरणीयः, तद् दृष्ट्वा निर्गतः सः। किमर्थम् इति चेत् दृष्ट्वा इत्यत्र यः क्त्वा प्रत्ययः अस्ति सः एव दर्शनक्रियायाः पूर्वकालिकतां ज्ञापयति। प्रत्ययबलात् एव अनन्तरक्रियायाः आनन्तर्यं सिद्धं भवति, प्रत्ययबलात् एव। अतः अनन्तरशब्देन नार्थः, नावश्यकः। यदि अनन्तरशब्दप्रयोगः एव इष्यते तर्हि दर्शनस्य इति प्रयुज्यताम्, दृष्ट्वानन्तरं न, दर्शनस्य अनन्तरम् इति प्रयोगः क्रियताम्। कर्तृकर्मणोः कृति इति षष्ठी सूत्रेण षष्ठी विभक्तिः भवति। विशेषणात् तच्छब्दात् अपि षष्ठी स्यात्। तदा च तस्य दर्शनस्य अनन्तरम् इति आनुपूर्वी, अतः तथा प्रयोगः एव वरम्। अथवा तद् दृष्ट्वा सः निर्गतः इति प्रयोगः क्रियताम्। एतादृशाः परिहर्तव्याः अन्ये केचन प्रयोगाः, यथा भोः बाला अनन्तरं स्नानं कृत्वा अनन्तरं पठ। स्नानं कृत्वानन्तरम् इति न वक्तव्यम्, स्नानं कृत्वा अनन्तरं पठ। स्नानं कृत्वा अनन्तरं पठ। सा वस्तूनि परिशील्य अनन्तरं धनं दत्तवती। इत्युक्ते अत्र सन्धिः भवति इति कारणतः तथा वक्तुं शक्यते। तद् दृष्ट्वा अनन्तरं तेन निर्गतं, तद्दृष्ट्वा अनन्तरम् इति पृथक् एव शब्दद्वयं
तयोः सन्धिः जातः अस्ति तथा वदन्ति चेत् साधयितुं शक्यते। तद् दृष्टवान् सः, अनन्तरं निर्गतवान्, तद्दृष्ट्वा अनन्तरं निर्गतः, तथा साधयितुं शक्यते। अत्रापि तथैव स्नानं कृत्वा अनन्तरं पठ, पृथक् शब्दद्वयं। स्नानं कृत्वानन्तरम् इति द्वौ शब्दौ योजयित्वा समासं कृत्वा तथा न वक्तव्यं। स्नानं कृत्वा अनन्तरं पठ इति तु वाक्यं शुद्धमेव। अन्ये केचन परिहर्तव्याः प्रयोगाः, इत्युक्ते तथा यथा दृष्ट्वानन्तरम् अस्ति तद्वत् कृत्वानन्तरं तथा न वक्तव्यम्। सा वस्तूनि परिशील्य अनन्तरं धनं दत्तवती। परिशील्यानन्तरम् इति समासं करोति चेत् तथा न वक्तव्यम्। परिशील्य अनन्तरं धनं दत्तवती तद् भवितुम् अर्हति। नो चेत् परिशीलनस्य अनन्तरम् इति वक्तव्यम्। सः किञ्चित् स्मृत्वा अनन्तरम् अवदत्। स्मृत्वानन्तरम् इति न वक्तव्यम्। स्मृत्वा अनन्तरं द्वयोर्मध्ये सन्धिः जातः अस्ति इति साधयितुं शक्यते, तथा चेत् वक्तुं शक्यते। अतः सा किञ्चित् स्मृत्वा अनन्तरम् अवदत्। भोजनं कृत्वा अनन्तरम् औषधं सेव्यताम्। भोजनं कृत्वा अनन्तरं, भोजनकरणानन्तरम् इत्यर्थे भोजनं कृत्वा अनन्तरम् इति न वक्तव्यम्। भोजनं कृत्वा अनन्तरम् औषधं सेव्यताम् इति कथयितुं शक्यते। अध्यापकः श्लोकम् उक्त्वा अनन्तरम् अर्थविवरणं कृतवान्। अत्रापि तथैव त्वं पुस्तकं मित्राय दत्त्वा अनन्तरं विद्यालयं गच्छ। पृथक् पृथक् शब्दद्वयम् इव प्रयुञ्ज्महे चेत् दोषः नास्ति। मेलनं कृत्वा समासं कृत्वा क्त्वान्तेन सह तन्न वक्तव्यम् इति तात्पर्यम्। अग्रिमं वाक्यमस्ति। निश्चिनोति इत्यस्य भूतकालरूपं निसचिनोत् इति। निश्चिनोति, चिनोति इति लट्लकारे रूपमस्ति, पूर्वम् उपसर्गः अस्ति, निस् इत्यस्ति। अतः वयं किं वदामः, यदा लङ्लकारः उच्यते तदा तत्र अडागमः भवति, तद् उपसर्गस्य अनन्तरमिति। दिशति इत्यस्ति, अदिशत् इति भवति। निर्दिशति इति निर् अदिशत् निरदिशत् इति भवति। ऋ आसीत् र अभवत्, तदेव निस् अचिनोत् निसचिनोत् इति भवति इति भ्रान्तिः। निश्चिनोति इत्यस्य भूतकालरूपं निसचिनोत् इति। निसचिनोत् इति अपशब्दः। निरचिनोत् इति प्रयोक्तव्यम्। निसचिनोत् न निरचिनोत्। निस् अचिनोत् इति स्थिते ससजुषो रुः इति सूत्रेण ऋत्वं भवति। ऋत्वं तु पदान्तत्वमात्रम् अपेक्षते न तु निमित्तान्तरम्। अतः निस् इत्यस्य ऋत्वं प्राप्यते एव। निर् अचिनोत् निरचिनोत्, तस्मात् निसचिनोत् इति रूपम् असाधु एव, निरचिनोत् इत्येव वक्तव्यम्। एवं तर्हि निश्चिनोति इत्यत्र कुतो ऋत्वं न इति प्रश्नः उदीयात्। निश्चिनोति इत्यत्र, निश्चिनोति इत्यत्रापि ऋत्वं तु प्राप्यते एव। खरिपरत्वात् ऋत्वस्य विसर्गः भवति, ततः विसर्गस्य सकारः भवति, ततश्च च्युत्वं भवति। अतः निश्चिनोति इति रूपम्। तन्नाम तत्रापि ऋत्वं प्राप्तमेव, तदनन्तरं तस्य विसर्गः, अनन्तरं विसर्गस्य सकारः, सकारस्य शकारः, एवं निश्चिनोति इति रूपं सिद्धं भवति। अग्रिमं वाक्यमस्ति। गृहस्वामी भृत्यं
कार्यं कारयति, भृत्यं कार्यं कारयति। भृत्यम् इति प्रयोगः साधुः एव, भृत्यम् इति प्रयोगः साधुः एव। भृत्येन इत्यपि प्रयोगः सम्भवति। पूर्वं कदाचित् एतादृशवाक्यानि आगतानि आसन्। भृत्येन कार्यं कारयति इति तु साधु एव, भृत्यं कार्यं कारयति इत्यपि साधुः। भृत्यः कार्यं करोति इति अन्यन्तावस्था, तत्र भृत्यः कर्ता अस्ति। न्यन्तावस्थायां सः प्रयोज्यकर्ता इति उच्यते। प्रयोजककर्ता प्रयोज्यकर्ता इति द्विविधः कर्ता भवति। अत्र तु सः प्रयोज्यकर्ता इति उच्यते। कृधातुप्रयोगे प्रयोज्यकर्तुः विकल्पेन कर्मसंज्ञा अस्ति, हृक्रोरन्यतरस्याम् इति सूत्रेण। अतः द्वितीयान्तः प्रयोगः साधुः एव। भृत्यं कार्यं कारयति, गृहस्वामी भृत्यं कार्यं कारयति इति प्रयोगः अपि साधुः एव। कर्मसंज्ञा अभावे तु कर्तुः तृतीया, कर्तृकर्मणोः तृतीया इति सूत्रेण। अतः भृत्येन इति प्रयोगः अपि साधुः। अतः द्विविधः प्रयोगः अपि साधुः एव। गृहस्वामी भृत्यं कार्यं कारयति, गृहस्वामी भृत्येन कार्यं कारयति, द्वयमपि शुद्धमेव। अस्मिन् अध्याये अन्तिमं वाक्यं। गृहस्वामिना भृत्येन कार्यं कार्यते, कर्मणि प्रयोगः। गृहस्वामिना भृत्येन कार्यं कार्यते। भृत्येन इति प्रयोगः अस्थाने। भृत्यः इति प्रथमान्तं प्रयोक्तव्यं। गृहस्वामिना भृत्यः कार्यं कार्यते। कार्यते इत्येतत् न्यन्तस्य कर्मणि रूपम्। न्यन्ते कर्मणि व्यवस्था तु बुद्धिभक्ष्यार्थशब्दकर्म भिन्नानां धातूनां प्रयोगे प्रयोज्यकर्मणः प्रथमा इति। तथा हि श्लोकः बुद्धिभक्ष्यार्थयोः शब्दकर्मणां च निजेच्छया प्रयोज्यकर्मण्यन्येषां न्यन्तानां लादयो मताः इति। कार्यते इत्येतत् बुद्धिभक्ष्यार्थकात् शब्दकर्मणः च भिन्नम् अस्ति, एतेभ्यः भिन्नं तत्। अतः तस्य प्रयोगे प्रयोज्यकर्तुः भृत्यपदात् प्रथमा एव स्यात्, न तु तृतीया। अतः भृत्यः इत्येव प्रयोगः स्यात् अत्र। तेन गृहस्वामिना भृत्यः कार्यं कार्यते इत्येव वक्तव्यं भवति। एतावता षड् अध्यायाः समाप्ताः अभवन्। सप्तमम् अध्यायं किञ्चित् परिशीलयामः तावत्। अग्रिमे पृष्ठे अस्ति सप्तमः अध्यायः। क्त्वा प्रत्ययविषये विशेषचिन्तनम् अत्र कृतम् अस्ति। क्त्वा प्रत्ययविषये ज्ञातव्यम् अधिकम् अस्ति इत्यतः तद्विषये पार्थक्येन किञ्चित् उच्यते अत्र। पृथगेव एकः अध्यायः कल्पितः अस्ति। किमर्थम् इति चेत् क्त्वा विषये किञ्चित् अधिकं ज्ञातव्यम् अस्ति। समानकर्तृकयोः उभयोः धात्वर्थयोः मध्ये पूर्वकालिके धात्वर्थे विद्यमानात् धातोः क्त्वा प्रत्ययः भवति। समानकर्तृकयोः पूर्वकाले इति सूत्रम्। यदि धातुः उपसर्गयुक्तः भवति तदा क्त्वा प्रत्ययस्य ल्यबादेशः भवति। एतत् सर्वं सर्वैः प्रायः ज्ञायते एव। इत्युक्ते एकः एव कर्ता क्रियाद्वयं करोति चेत् तदा पूर्वतनक्रियायाः निमित्तं क्त्वा प्रत्ययः भवति। रामः विद्यालयं गच्छति, पाठं पठति। विद्यालयगमनमपि रामः एव करोति, पाठपठनमपि रामः एव करोति।
क्रियाद्वयं करोति, विद्यालयं गत्वा पाठं पठति इति वयं जानीमः एव एतत् सर्वम्। कुत्र संशयः भवति इति चेत् इदानीम् एतद् वाक्यं परिशीलयामः। अत्र आगत्य कति दिनानि अतीतानि? अस्माकं नगरं प्रति कश्चन जनः आगतवान्। मम इदमिदानीं तस्य परिचयः अभवत्। तं पृच्छन् अस्मि, ओहो भवान् कदा अत्र आगतवान्? अन्यं प्रश्नं पृच्छामि, अत्र आगत्य कति दिनानि अतीतानि? आगतः कश्चन दिक्थादिषु अन्यतमः। नूतनाः अभ्यासिनः स्युः। दिक्थः नाम अर्थरहितः एकः शब्दः। सः शब्दोऽपि कस्यचित् संज्ञा भवितुम् अर्हति। यथा रामः कृष्णः गोविन्दः अस्ति, तथा कश्चन बालः अस्ति, तस्य एकं नाम दिक्थः इति। दिक्थादिषु तादृशेषु अन्यतमः जनः। आगतः कश्चन दिक्थादिषु अन्यतमः। अतीतानि तु दिनानि। एवम् आगमनस्य कर्ता दिक्थादिषु अन्यतमः, अयनस्य कर्तृ दिनम् अस्ति। वाक्यं पश्यन्तु। अत्र आगत्य कति दिनानि अतीतानि? आगमनम् इति एकं कार्यमस्ति, अतीतं नाम अयनम् इति द्वितीयं कार्यमस्ति। प्रथमकार्यं यदस्य आगमनस्य कर्ता कः? दिक्थादिषु अन्यतमः कश्चन बालः, सः आगतवान्। किन्तु अतीतानि कानि? दिनानि खलु। अतः तस्य कर्ता कः इति चेत् कर्तृदिनम् अस्ति। अयनस्य कर्तृ दिनम्। एवं कर्तृभेदः स्फुटः। मत्सदृशाः प्राथमिकाः अभ्यासिनः सन्ति इति कारणतः वदामि। इदानीम् एतादृशवाक्यम् उच्यते, सन्तोषः भवति, दुःखं भवति। कर्तृपदं किम् इति पृच्छामः चेत् सन्तोषः एव तत्र कर्ता। दुःखं भवति, कर्तृपदं किम् इति चेत् दुःखम् इत्येव कर्तृपदं तादृशवाक्येषु। अत एव वदामि अत्र दिनानि अतीतानि, तत्र अयनं यदस्ति तस्य कर्ता दिनमेव इत्यस्ति। अयनस्य कर्तृ दिनम्। एवं कर्तृभेदः स्फुटः। समानकर्तृकस्य अभावे अस्मिन् वाक्ये आगत्य इति प्रयोगः किं साधु इति प्रश्नः भवति। आगमनं तु कृतवान् दिक्थः, अयनं गमनं तु अकरोत् दिनम्। अतः कर्तृभेदः अस्ति। एवं कर्तृभेदे सति प्रथमं क्त्वा प्रत्ययः कथं? क्त्वा स्थाने लेपागतमस्ति, तद् कथमागतम् इति प्रश्नः भवितुम् अर्हति। एतादृशाः प्रयोगाः प्रयोग अनर्हाः न इति वदति शिष्टलोकः। शिष्टानां लोकः यः अस्ति सः लोकः वदति एतादृशप्रयोगाः अपि प्रयोगार्हाः, अङ्गीकारार्हाः एव। अतः एतद् वाक्यं न दुष्टम्। इत्युक्ते यत्र क्रियाद्वयमस्ति, द्वयोः क्रिययोः कर्तारौ भिन्नौ, तत्रापि क्त्वा अङ्गीकर्तुं शक्यम् इति। अत्र स्थितस्य इति पदम् अद्याहार्यम्। तर्हि कथं साधुत्वं वक्तव्यम् इति चेत् एकः सरलः उपायः अस्ति। वाक्ये यः शब्दः नास्ति तस्य शब्दस्य मनसि आकलनम् अध्याहारः इत्युच्यते। अध्याहर्तव्यम्। स्थितस्य इति पदम् अध्याहार्यम्। तदा यः आगतः सः एव स्थितः अपि। अतः तयोः समानकर्तृकता। किं वाक्यं भवति? अत्र आगत्य स्थितस्य कति दिनानि अतीतानि। अत्र आगमनस्य कर्ता अपि दिक्थः एव। अत्र स्थितिः कस्य अस्ति? दिक्थस्य एव। अतः स्थितेः अपि कर्ता दिक्थस्य एव, दिक्थः एव। अतः क्रिययोः समानकर्तृत्वम् आगतम्। अतः तयोः समानकर्तृकता।
तस्मात् न कश्चित् दोषः। अयम् अध्याहारक्रमः मल्लिनाथेन प्रदर्श्यते। मल्लिनाथः महापण्डितः, सः पञ्चमहाकाव्यानामपि व्याख्यानं कृतवान् अस्ति। सः मल्लिनाथस्तु नामूलं लिख्यते किञ्चित् इति प्रतिज्ञां कृत्वा एव पञ्चानां महाकाव्यानां व्याख्यानाय उद्युक्तः। प्रसिद्धानां पञ्चमहाकाव्यानां तथैव मेघदूतस्यापि व्याख्यानं कृतवान् अस्ति मल्लिनाथः। तेन सा प्रतिज्ञा आन्तं पालिता। सर्वत्रापि यत्किञ्चित् वदति चेत् मूलं दर्शयति एव, नामूलं लिख्यते किञ्चित् इति। यत्र समर्थन अनर्हता तत्र सः लिखति महाकविप्रयोगात् साधुः। महाकविप्रयोगः अस्ति, तस्मात् साधुः इति सः वदति। साधुत्वरूपेण महाकविप्रयोगं सः उदाहरति। तस्मात् तेन यत् समर्थितं तद् स्वीकारार्हमेव इति सिद्धम्। अन्ये व्याख्याकारादयः अपि एतादृशान् प्रयोगान् अङ्गीकुर्वन्ति। मल्लिनाथेन उक्तमस्ति इति चेत् अन्ये अङ्गीकुर्वन्ति एव। केचन प्राचीनप्रयोगाः यथा मत्प्रसूतिमनाराध्य प्रजाते न भविष्यति। रघुवंशे नन्दिनी धेनुः दिलीपम् उद्दिश्य शापं ददाति। कं शापं दत्तवती इति चेत् माम् उपेक्ष्य भवान् गतवान्, तस्मात् कारणात् शापं ददामि। किमिति इति चेत् मत्प्रसूतिमनाराध्य प्रजाते न भविष्यति। अत्र प्रथमं वाक्यं चिन्तयामः चेत् मत्प्रसूतेः आराधनं कः करोति? दिलीपः। आराधनस्य कर्ता दिलीपः। प्रजाते न भविष्यति। भविष्यति इति यदि क्रियापदमस्ति तस्य कर्ता भवति प्रजा। अतः द्वयोः समानकर्तृत्वं नागतम्। अनाराध्य इति कथं लेप् आगतम् इति चेत् अत्रापि मत्प्रसूतिम् अनाराध्य स्थितस्य ते प्रजा न भविष्यति। अध्याहारः करणीयः। द्वितीयं भक्ष्याशया हि मञ्जूषां दष्ट्वा कुस्तेन भक्षितः। चन्द्रालोके एकः प्रयोगः अस्ति। आखुः नाम मूषिकः भक्ष्यस्य आशया सः अहिमञ्जूषां प्रविष्टवान्। सर्पस्य पेटिका आसीत्, तां पेटिकां प्रविष्टवान्। भक्ष्याशया हि मञ्जूषां प्रविश्य दष्ट्वा, दशनं कृतवान्। दशनं कृत्वा रन्ध्रं कृत्वा अन्तः प्रविष्टवान्। भक्ष्याशया हि मञ्जूषां दष्ट्वा दंशनं सः कृतवान्, तेन भक्षितः अभवत्। भक्षणकर्ता कः इति चेत् अहिः सर्पः। दशनं तु कृतवान् मूषिकः, तत्र भक्षणं तु कृतवान् सर्पः। भिन्न कर्तृत्वम् आगतं खलु इति चेत् भक्ष्याशया हि मञ्जूषं दष्ट्वा स्थितः पूजिकः। अध्याहारः करणीयः। दृष्ट्वेमं स्वजनं कृष्ण सीदन्ति मम गात्राणि। भगवद्गीतायाः प्रयोगः। अर्जुनः कृष्णं वदन् अस्ति, दृष्ट्वेमं स्वजनं कृष्ण। हे कृष्ण, एनं स्वजनं दृष्ट्वा कः दर्शनं कः करोति? अहं करोमि। दृष्ट्वा इमं मम गात्राणि सीदन्ति। सीदन्ति इति क्रियापदस्य कर्ता बहुवचने अस्ति। कर्तारः के इति? कर्तॄणि कानि इति चेत् गात्राणि। दर्शनस्य कर्ता अहमस्मि। दृष्ट्वेमं सजनं कृष्ण मम गात्राणि सीदन्ति। अतः इमं स्वजनं दृष्ट्वा स्थितस्य मम इति अध्याहारः करणीयः। केशेषु केशेषु गृहीत्वा
इदं युद्धं प्रवृत्तम् इति केशाकेशे सिद्धान्तकौमुद्याम् उदाहरणमस्ति। सो केशेषु केशेषु गृहीत्वा ग्रहणं कः करोति इति चेत् युद्धं यः करोति युद्धकर्ता सः अत्र ग्रहणं करोति। किन्तु किं प्रवर्तते? युद्धं प्रवर्तते। प्रवृत्तम् इत्यस्य कर्ता तु युद्धम् अस्ति। एवम् एतादृशाः बहवः प्रयोगाः सन्ति। स्थितादिपदानाम् अध्याहारेण एव एतेषु उदाहरणेषु क्त्वा प्रयोगः समर्थनीयः भवति। तस्मात् स्पष्टं यत् एतादृशाः प्रयोगाः शिष्टसम्मताः शिष्ट असम्मताः न इति। तथापि आगतस्य भवतः कति दिनानि अतीतानि इत्येवमादिक्रमेण वाक्ययोजनमेव प्रशस्ततरम्। भवान् अत्र आगत्य कति दिनानि अतीतानि इति कथनापेक्षयापि आगतस्य भवतः कति दिनानि अतीतानि इति प्रयोगः प्रशस्ततरः। क्त्वान्तादीनां प्रत्ययानां प्रयोगेण अत्र निर्वाहः शक्यः, तथैव प्रयोगः वरम्। एतावता अद्यतनं पाठं समापयामि। नमो नमः।